रथोधौ बालानपि निनीशतां भीमतां कोऽपि गोपालपोतः पोतैवास्तु नः। प्रत्यक्षलक्षणं निरूपितम्। इदानीं तत्र विभागः क्रियते। तच्च इन्द्रियसन्निकर्षजं ज्ञानं द्विविधं निर्विकल्पकं सविकल्पकं चेति। इन्द्रियसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इति निरूपितम्। तत् ज्ञानं द्विविधं निर्विकल्पकं सविकल्पकं चेति। तत्र इन्द्रियसन्निकर्षानन्तरमेव द्रव्यादिस्वरूपमात्रावगाहि शब्दानुगमशून्यं यत् सम्मुग्धज्ञानं जायते तत् विशिष्टकल्पनाभावात् निर्विकल्पकमित्युच्यते। यत्तु तदनन्तरं शब्दस्मरणसहकृतं जात्यादिविशिष्टवस्तुविषयं रक्तोऽयं घटोऽयम् इत्यादि व्यक्तविज्ञानं तत् सविकल्पकम् इत्येवं निर्विकल्पकसविकल्पयोः ज्ञानयोः भेदं वदन्ति। अत्र सामान्यतः अस्माभिः तर्कशास्त्रे निष्प्रकारकं ज्ञानं निर्विकल्पकम् इति अस्माभिः पठ्यते। परन्तु निष्प्रकारकं ज्ञानं निर्विकल्पकम् इति लक्षणम् अभिप्रेत्य निर्विकल्पकज्ञानम् एते न निरूपयन्ति। यतोहि कश्चित् प्रकारस्तु भवेदेव, निष्प्रकारकं ज्ञानम् इति तु न। नूनं कश्चित् प्रकारो भवेत्, परन्तु तर्हि निर्विकल्पकज्ञानम् इति केन अभिप्रायेण उच्यते इत्युक्ते व्यवहार अजनकं ज्ञानं। तत्र यद्यपि किञ्चित् प्रकारविशिष्टं भवति तथापि तदुल्लेखयोग्यं न भवति। व्यावृत्ताकारेण न ज्ञायते इति कृत्वा तत् ज्ञानं व्यवहारं न प्रयोजयति। पश्चात् सविकल्पकज्ञानं जायते, अनन्तरं व्यवहारो जायते इत्येव एतेषाम् आशयः। अतः सम्मुग्धज्ञानम् इति शब्दः उच्यते। बालमूकादिविज्ञानम् इत्युच्यते। यथा बालानां स्तनन्धयानां नूतनतया यत्किञ्चित् दृश्यते तदानीं किञ्चित् इन्द्रियसन्निकर्षजन्यं ज्ञानं किञ्चित् जायते, परन्तु शब्दादिस्मरणं न भवति, शक्तिग्रहो नास्ति तेषां, तत् किमिति व्यवहर्तुं न शक्यते, किमपि न ज्ञायते। इन्द्रियसन्निकर्षेण तु किञ्चित् ज्ञानं जायते, इदमेव यत्किञ्चिदिदम् इति, एवम् आकारकं ज्ञानम् इति। अत एव तर्कसङ्ग्रहे कुत्रचित् पाठे यत्किञ्चिदिदम् इति ज्ञानम् इति लिख्यते, तत् तर्कशास्त्ररीत्या न युक्तम्। तर्कशास्त्ररीत्या यत्किञ्चित् इदम् इति ज्ञानं निर्विकल्पकज्ञानं न, परन्तु मीमांसकादिरीत्या यत्किञ्चिदिदम् इति ज्ञानं निर्विकल्पकज्ञानमेव। तस्मात् तर्कसङ्ग्रहे तथा न लेखनीयं, सः पाठः अशुद्धः, परन्तु सः विषयस्तु मीमांसकादिरीत्या सम्मतः इति ज्ञातव्यम्। तदेव उच्यते। तत्र इन्द्रियसन्निकर्षानन्तरमेव द्रव्यादिस्वरूपमात्रावगाहि शब्दानुगमशून्यं, शब्द अविषयकं यत् सम्मुग्धाकारं ज्ञानं सम्मुग्धज्ञानं जायते तत् विशिष्टकल्पनाभावात्। सम्मुग्धत्वं नाम व्यावर्तकधर्म अप्रकारकत्वं, तदेव सम्मुग्धत्वम् इत्युच्यते। ज्ञाने सम्मुग्धज्ञानं, ज्ञाने सम्मुग्धत्वं नाम किम् इति पृष्टे व्यावर्तकधर्म अप्रकारत्वं। सम्मुग्धज्ञानं जायते तत् विशिष्टकल्पनाभावात् निर्विकल्पकम् इत्युच्यते। यत्तु तदनन्तरं शब्दस्मरणसहकृतं जात्यादिविशिष्टवस्तुविषयं रक्तोऽयं घटोऽयम् इत्यादि व्यक्तविज्ञानम् इतरस्माद् व्यावृत्ताकारेण भासमानं विज्ञानं तत् सविकल्पकम् इति स्पष्टम्। तत्र शाब्दिकाः निर्विकल्पकं नास्तीत्याहुः। शाब्दिकाः नाम वैयाकरणाः, ते निर्विकल्पकज्ञानं न स्वीकुर्वन्ति। वस्तुगत्या निर्विकल्पकज्ञानं न स्वीकुर्मः इति ते कण्ठतः नोक्तवन्तः, तथापि तेषाम् आशयं दृष्ट्वा तैः निर्विकल्पकज्ञानं न स्वीक्रियते इति अस्माभिः अवगन्तुं शक्यम्। कथमित्युक्ते नसोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते इति भर्तृहरिः वदति। नसोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते, शब्दानुगमं विना ज्ञानमेव नास्ति इति तत्र पङ्क्त्यर्थः। शब्दानुगमो नाम कोऽर्थः? शब्दविषयकत्वम्। एवञ्च यत्किञ्चित् ज्ञानं जायते तत्र तद्वाचकशब्दोऽपि विषयः, वाचकशब्दो वा लाक्षणिकशब्दो वा कश्चित् शब्दः विषय एव भवति।
यदा किञ्चित् वस्तु प्रतीयते तद्वाचकेन तद्बोधकेन वा शब्देन सहैव प्रतीयते इत्यर्थः। तर्हि सर्वस्यापि ज्ञानस्य वस्तुबोधकशब्दविषयकत्वम् आगतम्। तर्हि निर्विकल्पकज्ञानं नाङ्गीक्रियते इति अर्थात् सिद्ध्यति तेषां मतम्। तदेव उच्यते तत्र शाब्दिकाः निर्विकल्पकं नास्ति इत्याहुः इति। तदुक्तं न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमात् ऋते शब्दानुगमं विना प्रत्यय एव नास्ति इति। तदयुक्तं पूर्वम् अर्थदर्शनाभावे शब्दस्मरणस्य हेत्वभावप्रसङ्गात्। खण्डनं स्पष्टमस्ति। सर्वस्मिन्नपि ज्ञाने वस्तु बोधकशब्दोऽपि भासते इति कथं भवता निरूपयितुं शक्यते? केवलं वक्तुं शक्यते परन्तु निरूपयितुं न शक्यते। यतोहि अर्थस्मरणस्य कारणं किम् इति वक्तव्यम्। स्मरणं तु शब्दज्ञानं विना न भवति। न क्षम्यतां, शब्दस्मरणस्य किं कारणम् इति वक्तव्यं। शब्दस्मरणं तु अर्थज्ञानं विना न भवति। तस्मात् अर्थविषयकनिर्विकल्पकज्ञानं वा प्रथमतो जायते इति वक्तव्यम्। तदनन्तरं तद्वाचकस्य शब्दस्य स्मरणं, तत्र क्रमः अपेक्षते। तत्र वस्तुगत्या शब्दज्ञानम् इतोपि पश्चादेव भवति। सम्मुग्धाकारज्ञानानन्तरं झटिति शब्दस्मरणम् इत्यपि न शक्यते। व्यावर्तकधर्मो यदा प्रतीयते ततः परमेव घटः पटः इति वा शब्दः अस्माभिः प्रयोक्तुं शक्यते, स्मर्तुं शक्यते। प्रयोगस्तु पश्चात् भवतु, स्मर्तुमपि शक्यते। कदा इत्युक्ते अर्थे विद्यमानस्य इतरव्यावर्तकस्य धर्मस्य भाने सत्येव शब्दः, निष्कृष्टः शब्दः स्मर्तुं वा प्रयोक्तुं वा शक्यते इति कृत्वा सर्वस्यापि ज्ञानस्य यदि शब्दविषयकत्वमस्ति इत्युच्यते तर्हि शब्दस्मरणस्य को हेतुः इति तु भवता नैव निरूपयितुं शक्यते। तस्मात् सर्वस्मिन्नपि ज्ञाने शब्दोऽपि विषयः इत्येतन् मतम् अयुक्तम्। अतः निर्विकल्पकज्ञानम् अवश्यम् अङ्गीकर्तव्यम् इति समर्थितम्। इदानीं बौद्धाः किं वदन्ति इत्युक्ते सौगतास्तु निर्विकल्पकमेव प्रत्यक्षमाश्रित्य सविकल्पकस्य प्रमाणत्वं प्रत्यक्षत्वं च नास्ति इत्याहुः। सौगतमते बौद्धमते निर्विकल्पकमेव ज्ञानं प्रमा इति स्वीकृतं। निर्विकल्पकमेव प्रत्यक्षम् इति स्वीकृतं। प्रत्यक्षज्ञानं निर्विकल्पकमेव भवति, सविकल्पकं ज्ञानं प्रत्यक्षं न भवति। यदि भवति तर्हि प्रमा न भवति। सविकल्पकज्ञानं प्रत्यक्षमिति लोके उच्यते परन्तु प्रमा न इति वदति। यतोहि तत्सर्वं कल्पनया प्रत्यक्षं कल्पनापोढम् इति शब्दः वाक्यं तैः उच्यते। कल्पनया अपोढं, कल्पनाशून्यम् इत्यर्थः। नाम जात्यादिकल्पनाः पश्चात् तत्र आगताः भवन्ति। तत्सर्वं वासनाबलात् प्रतीयते। तत्सर्वं इन्द्रियेण भासते इति नास्ति। तस्मात् इन्द्रियेण तु वस्तुस्वरूपमेव गृह्यते इति मत्वा बौद्धाः किं वदन्ति? निर्विकल्पकमेव प्रत्यक्षम् इति मतम् आश्रित्य सविकल्पकं प्रत्यक्षं लोके अस्ति किल इति पृष्टे सविकल्पकस्य प्रमाणत्वं प्रत्यक्षत्वं च नास्ति इत्याहुः। सविकल्पकं ज्ञानं प्रत्यक्षम् इति लोके वदन्ति परन्तु वस्तुगत्या विचार्यमाणे तत् प्रत्यक्षमेव न प्रमापि न, प्रत्यक्षमेव न प्रमापि न इति प्रत्यक्षत्वं प्रमात्वं, प्रमाणत्वं नाम प्रमात्वम् इत्यर्थः। प्रमात्वं च तत्र नास्ति, सविकल्पकज्ञाने नास्ति इति आहुः। यतोहि ये विकल्पाः तत्र भासन्ते ते विकल्पाः इन्द्रियसन्निकर्षप्रयोज्याः न भवन्ति इति तेषाम् आशयः। तदप्ययुक्तम्। तस्य प्रत्यक्षतया लोकसिद्धस्य निषेधे लोकविरोधात् इति। तत्र सिद्धानुगममात्रं हि कर्तुं युक्तं परीक्षकैः न सर्वलोकसिद्धस्य लक्षणेन निवर्तनम् इत्युक्तं भट्टपादैः। भट्टवार्तिकमिदं सिद्धानां लोकव्यवहारसिद्धानाम् अनुगमाय इतरव्यावृत्तरूपपरिज्ञानाय इत्युक्ते लक्ष्याणां सर्वेषाम् अनुगमः कर्तव्यः, अलक्ष्याणां व्यावृत्तिश्च कर्तव्या। एतत् लक्षणस्य कृत्यम् एवं किल। लक्ष्याणां सर्वेषां सङ्ग्रहः कर्तव्यः,
अलक्ष्याणां च व्यावृत्तिः कर्तव्या। एतदर्थं लोकसिद्धं व्यवहारं जनीनं व्यवहारं स्वीकृत्य लक्षणानि प्रणेतव्यानि भवन्ति। स्वयमेव किञ्चित् लक्षणम् उक्त्वा तत्र लोकव्यवहारविरोधे पृष्टे लोकव्यवहारः यथा कथञ्चित् अस्तु इति प्रष्टुं वक्तुं न शक्यते। यतः व्यवहारार्थमेव लक्षणस्य प्रणेतव्यत्वात् इति। एवञ्च पश्यन्तु, तस्य प्रत्यक्षतया लोकसिद्धस्य सविकल्पकज्ञानस्यापि प्रत्यक्षतया लोकसिद्धत्वम् अस्ति इति कृत्वा तस्य प्रत्यक्षत्वमेव नास्ति, प्रमात्वं नास्ति इत्यादि कथनं न युक्तं, लोकविरोधो भवति इति। तर्हि सन्निकृषं विना कथं भासन्ते, केवलं वासनया किल भासन्ते ते सर्वे धर्माः इत्युक्ते न। तत्र व्यावर्तकधर्माः ये भवन्ति तैः सहापि सन्निकृषो भवत्येव। सन्निकृषो न भवति इति केन उक्तं? सन्निकृषास्तु उच्यन्ते किल नैयायिकैः, अन्यैश्च दार्शनिकैः सन्निकृषाः उच्यन्ते एव। तस्मात् सन्निकृषप्रयुक्तमेव तेषां भानम्। अतः लोकानुसारेण सन्निकृषजन्यं ज्ञानं प्रत्यक्षम् इत्येव लक्षणं वक्तव्यं। तदुक्तं। चन्द्रशब्दाभिधेयत्वं शशिनो यो निषेधति स एव सविकल्पस्य प्रत्यक्षत्वं निवारयेत् इति। उपहासार्थं वाक्यमिदं पश्यन्तु। चन्द्रशब्दस्य अभिधेयः कः? शशि इति कश्चन वदति। एतत्तु न इति यः निषेधं करोति, चन्द्रशब्दस्य शशि इति अर्थः न भवति इति यः निषेधति स एव सविकल्पस्य प्रत्यक्षत्वं निवारयेत्। इत्युक्ते यः लोकव्यवहारम् अनुसर्तुं नेच्छति, लोकव्यवहारः अनुसर्तव्यः इत्युक्ते सर्वोऽपि लोकव्यवहारः अनुसर्तव्यः इति न, परन्तु अबाधितः सार्वजनीनश्च यः लोकव्यवहारः सः सर्वैः चिन्तकैः अनुसर्तव्य एव, अन्यथा स्ववचनव्याघातः इत्यादि दोषाः भवन्ति। अतः एवं न कर्तव्यम् इत्यत्र तात्पर्यम्। यः शशि चन्द्रशब्दवाच्यो न इति निषेधं करोति सः यत्किमपि निषेधं कुर्यात्, घटः कलशशब्दवाच्यो न यत्किमपि वदेत्, एवञ्च तेन सह वादो न कर्तव्यः, निग्रहस्थानम् इति दोषो भवति इति उक्तम्। किञ्च सविकल्पकानन्तरम् एव अर्थक्रियादर्शनात् तस्य अर्थक्रियाकारित्वलक्षणं प्रमाणत्वं दुर्निवारं। प्रत्यक्षत्वं यथा सिद्ध्यति सविकल्पकज्ञानस्य तथा प्रमात्वमपि सिद्ध्यति इति वक्तुम् इयं पङ्क्तिः। प्रत्यक्षत्वं सिद्ध्यति लोकरीत्या, सन्निकर्षप्रयोज्यत्वं वक्तुं शक्यते इत्येतत् सर्वम् उक्तम्। इदानीं किमुच्यते? प्रमात्वमपि वक्तुं शक्यते एव। प्रमात्वं च अस्मदुक्तरीत्या अवश्यं वक्तुं शक्यते, तद्वति तत्प्रकारकत्वरूपं वा तार्किकोक्तरीत्या, अथवा अज्ञाततत्त्वार्थज्ञागोचरत्वं वा प्रमात्वम् अस्मदुक्तरीत्या। एतादृशं प्रमात्वं सविकल्पकप्रत्यक्षस्य अवश्यं वक्तुं शक्यते। तावन्मात्रं न, वस्तुगत्या विचार्यमाणे बौद्धेन उक्तं यत् प्रमात्वं तदपि तत्र अस्ति एव इति इदानीम् आचार्यः प्रदर्शयति। बौद्धेन किमुक्तम्? अविसंवादिज्ञानं प्रमा इत्युक्तम्। अविसंवादित्वं नाम किम्? अर्थक्रियाकारित्वम् इत्युक्तम्। एवञ्च अर्थक्रियाकारित्वे सति ज्ञानत्वं प्रमात्वम् इति तस्य प्रमालक्षणम्। केवलम् अर्थक्रियाकारित्वं मात्रम् उच्यते चेत् घटादिषु वर्तते। सत्त्वं केवलम् अर्थक्रियाकारित्वं नाम सत्त्वस्य लक्षणं तत्। सत्त्वं नाम अर्थक्रियाकारित्वम् इति बौद्धाः वदन्ति। अर्थक्रियाकारित्वे सति ज्ञानत्वम् इत्युक्ते प्रमायाः लक्षणं बौद्धरीत्या। एवञ्च अर्थक्रिया नाम सफलप्रवृत्तिजनकत्वम्, अर्थक्रियाकारित्वं नाम सफलप्रवृत्तिजनकत्वम् इति अस्माभिः व्याख्यानं कृतम्। एवञ्च अन्ततो गत्वा सफलप्रवृत्तिजनकं यत् ज्ञानं तत् प्रमा इति बौद्धेन उक्तं भवति। तर्हि पश्यन्तु, बौद्धाः तत्र सविकल्पकज्ञानस्य सफलप्रवृत्तिजनकत्वं न प्रतीयते वा? अवश्यं प्रतीयते खलु। तस्मात् सफलप्रवृत्तिजनकत्वरूपं अर्थक्रियाकारित्वं सविकल्पकज्ञानस्यापि अस्ति इति कृत्वा भवद्भिः यत् प्रमालक्षणं प्रणीतं तत् तत्र अस्ति एव इति कृत्वा अवश्यं स्वीकर्तव्यमेव। सविकल्पकज्ञानस्यापि प्रमात्वं प्रत्यक्षत्वं च स्वीकर्तव्यमेव इति अस्माकं सिद्धान्तः उक्तः। तदुपरि बौद्धः पृच्छति, ननु अर्थक्रियाकारित्वम् अस्य अर्थतः
अविप्रकर्षाभावात् दैवागतमेव न स्वाभाविकम् इति। अत्र अर्थक्रियाकारित्वं सविकल्पकज्ञानस्य दृश्यते किल इति अस्माभिः पृष्टं। तदा सः वदति सत्यं कुत्रचित् दृश्यते, परन्तु तावता तत् तस्यैव इति न मन्तव्यं। तस्यैव न इति कथं न मन्तव्यम् इति चेत् दैवागतं तत् इति उच्यते। दैवागतं नाम यादृच्छिकम् इत्यर्थः, न तु नियतकारणजन्यं। यदा नियतकारणजन्यं भवति तदा तस्यैव तत् कार्यम् इति निश्चेतुं शक्यते। इदानीं तथा न, दैवागतं कुत्रचित् सविकल्पकज्ञानेन अर्थक्रिया भवति, कुत्रचित् न भवति, उभयथापि दृश्यते। तर्हि अर्थक्रियाकारित्वं सविकल्पकस्यैव इति अस्माभिः निर्णेतुं न शक्यते इति उपपादयति। दृष्टान्तमुखेन इदं प्रदर्शनीयं, तदा स्पष्टीभवति। यथा आहुः मणिप्रदीपप्रभयोर्मणिबुद्ध्याभिधावतोः मिथ्याज्ञानाविशेषेऽपि विशेषोऽर्थक्रियां प्रति इति। मणिप्रदीपप्रभयोः, तत्र प्रभा द्वेधा भवितुमर्हति, एका मणिप्रभा अपरा प्रदीपप्रभा। तत्र मणिप्रभायाम् एकस्य मणिबुद्धिर्जाता, अपरस्य पुरुषस्य प्रदीपप्रभायां मणिबुद्धिर्जाता। यः मणिप्रभायां मणित्वभ्रान्त्या मणिं ग्रहीतुं गच्छति सः मणिं लभते, यतोहि मणिप्रभायां खलु तस्य मणित्वभ्रान्तिर्जाता। मणिप्रभां दृष्ट्वा मणिः इति कश्चित् भ्रान्तिं प्राप्तवान्, सः ग्रहीतुं गच्छति, तत्र मणिरप्यस्ति इति कृत्वा मणिं लभते। अपरस्तु प्रदीपप्रभां दृष्ट्वा अयं मणिः इति भ्रान्तिं प्राप्तवान्, सोऽपि धावति ग्रहीतुं, परन्तु सः मणिं न लभते। एवञ्च मणिप्रदीपप्रभयोर्मणिबुद्ध्या अभिधावतोः मिथ्याज्ञानाविशेषेऽपि, वस्तुगत्या द्वयमपि मिथ्याज्ञानं, तथापि अर्थक्रियां प्रति विशेषो वर्तते। तावदेव। एकत्र तु अर्थक्रिया अस्ति, अपरत्र अर्थक्रिया नास्ति। तावता तत्र एकस्य ज्ञानस्य प्रमात्वम् अपरस्य अप्रमात्वम् इति वक्तुं न शक्यते। अत एव अनेन किं सूच्यते, अर्थक्रियाकारित्वं त्वे सति ज्ञानत्वम् इदं प्रमात्वस्य लक्षणमेव न वक्तव्यम् इत्यपि अनेन सूच्यते। न, अनेन सूच्यते इति न वक्तव्यं। वस्तुगत्या इदं बौद्धस्य वाक्यं। बौद्धेन इदं यदा उच्यते तदा अस्माभिः तत् प्रष्टुं शक्यते। बौद्धस्य वस्तुगत्या स्ववचनविरोधः एव अत्र आगच्छति। पश्यन्तु, सः किं वदति, अर्थतः अविप्रकर्षाभावात् दैवागतमेव इति। एकत्र अर्थतः अविप्रकर्षो वर्तते। अविप्रकर्षो नाम सामीप्यम् इत्यर्थः, विप्रकर्षो नास्ति। कुत्र विप्रकर्षो नास्ति? मणिप्रभायां मणेः विप्रकर्षो नास्ति। मणिप्रभा मणिसम्बन्धिनी प्रभा इति कृत्वा मणिप्रभायां यः मणिबुद्धिं प्राप्तवान् सः यदा अभिधावति तदा मणिं लभते। तत् कस्मात् कारणात्? मणिप्रभायां मणित्वप्रतीतिः प्रमा इति कृत्वा न। पश्यन्तु, मणिप्रभायां मणिबुद्धिः प्रमा इति कृत्वा सः मणिं लभते इति न, किन्तु मणिप्रभया सह मणेः विप्रकर्षो नास्ति, अविप्रकर्षो वर्तते, अव्यवधानं वर्तते इति कृत्वा मणिप्रभायां यः मणिबुद्धिं प्राप्तवान् सः गत्वा मणिं लभते। प्रदीपप्रभायां यः मणिबुद्धिं प्राप्तवान् सः गत्वा न लभते। तत्र किं कारणम् इत्युक्ते, एकं ज्ञानं प्रमा, अपरं ज्ञानं भ्रमः इति कृत्वा न, ज्ञानद्वयमपि भ्रम एव, परन्तु एकत्र अर्थतो विप्रकर्षो नास्ति, एकत्र अर्थतः विप्रकर्षो वर्तते इति कृत्वा एतत् फले वैलक्षण्यं जातम् इत्येव। वस्तुतस्तु अयं विकल्पो मिथ्या अवस्तुभूतसामान्यादिविषयत्वात् इति। वस्तुतस्तु किं वक्तव्यं? एतावता किम् उक्तं, तत्र अर्थक्रियाकारित्वम् अस्य न, यत्र सविकल्पकज्ञानं ज्ञानाद् अर्थक्रिया जायते इति भवता उच्यते, तत्रापि सविकल्पकज्ञानस्य अर्थक्रियाकारित्वम् इति न मन्तव्यं। कुत्रचित् दृश्यते चेत् तद्दैवादिति वक्तव्यं। यथा मणिप्रभायां मणिबुद्ध्या अभिधावतः पुरुषस्य मणिलाभो भवति इत्यस्य कारणं किं? दैवात्। दैवात् सः मणिप्रभायां मणिबुद्धिं प्राप्तवान्, न तु प्रदीपप्रभायाम् इति कृत्वा सः मणिं लभते। तावता तत्र सविकल्पकज्ञानस्य प्रमात्वम् इति नास्ति, सविकल्पकज्ञानस्य तत्र अर्थक्रियाकारित्वं नास्त्येव। अतः अर्थक्रियाकारित्वं प्रमात्वं
इति प्रमालक्षणं सम्यक् कर्तुमेव सः इच्छति। तत्र सविकल्पकज्ञानस्य अर्थक्रियाकारित्वं नास्ति इत्येव वदति। दैवादेव तस्य मणिलाभः। सविकल्पकज्ञानस्य अर्थक्रियाकारित्वबलात् मणिलाभ इति न, किन्तु दैवात् मणिलाभः इति वक्तव्यं। तस्मात् अर्थक्रियाकारित्वं प्रमात्वम् इति, अर्थक्रियाकारित्वे सति ज्ञानत्वं प्रमात्वम् इति युज्यते इति बौद्धस्य आशयः। वस्तुतस्तु अयं विकल्पः मिथ्या, विकल्प एव मिथ्या इति वदामः इति। विकल्पः सर्वोऽपि अविद्याकल्पितः, तस्मात् मिथ्या। अविद्या इति वासनाविशेषः बौद्धमते स्वीक्रियते। अनादिवासनाविशेषः अस्ति, तत् कल्पितं, तद्वशात् भासमानम् इत्यर्थः। तस्मात् मिथ्या, विकल्पः सर्वोऽपि मिथ्या। अवस्तुभूतसामान्यादिविषयत्वात्, सामान्यं नाम जातिः, सामान्यादिकं विषयीकरोति किल। अयं घटः इति ज्ञानं सामान्यं विषयीकरोति। सामान्यं नाम जातिः, जातिश्च अवस्तुभूता। यतोहि बौद्धमते जातिर्नाङ्गीक्रियते, तत्स्थाने अपोहः इति कश्चन पदार्थः अङ्गीक्रियते। यथाशक्ति भावपदार्थः नैव अङ्गीकर्तव्यः इति बौद्धमतम्। तस्मात् जातिः इति कश्चन भावपदार्थो मास्तु। जात्या यत् कार्यं निर्वोढव्यं तत् कार्यम् अपोहपदार्थेन निर्वोढुं शक्यते इति जातिस्थाने अपोहं कल्पयन्ति। तस्मात् जातिः इति नास्त्येव इति तेषां मतम्। अपोहो नाम, अपोह इति शब्दः तदन्यापोहः इति वक्तव्यं। तदन्यापोहः इति वक्तव्ये तस्य एकदेशग्रहणं कृत्वा अपोहः अपोहः इति उच्यते। तदन्यापोहः इत्यर्थः, तद्भिन्नभिन्नत्वम् इत्यर्थः। गोषु सर्वेषु, गोषु सर्वासु, सर्वेषु इति वा भवतु, गोषु सर्वेषु गो भिन्नभिन्नत्वमस्ति। एवञ्च गो भिन्नभिन्नत्वं सकल गवानुगतं रूपं, सकलगोषु अनुगतं रूपं भवति। तस्मात् गोत्वम् इति अतिरिक्तः भावपदार्थो मास्तु इति बौद्धानाम् आशयः। तस्मात् सामान्यादिकम् अवस्तुभूतं भवति, तद्विषयीकरोति इति कृत्वा तेषां ज्ञानानाम् एतादृश अयं घटः इत्यादि ज्ञानानां मिथ्यात्वं भवति। तत्र विकल्पः मिथ्या इति चेत् मैवम् अनुमानविकल्पस्यापि अप्रामाण्यप्रसङ्गात् इति। तत्र साक्षादेव खण्डनं क्रियते। बौद्धमते अनुमानम् इति प्रमाणम् अङ्गीक्रियते न वा? अङ्गीक्रियते। तर्हि अनुमानेन जायमाना या अनुमितिः सा प्रमा इति अङ्गीकर्तव्यं किल? सत्यं। परन्तु अनुमानेन जायमानं ज्ञानं सर्वथा निर्विकल्पकं न भवति, किन्तु सविकल्पकमेव भवति इति कृत्वा अनुमानविकल्पस्यापि अनुमानेन जायमाना अनुमितिरूपः यः, अनुमितिरूपं यत् सविकल्पकं ज्ञानं तस्यापि अप्रामाण्यमेव स्यात्। कुतः? सविकल्पकत्वात्। सामान्यादेर्वस्तुत्वस्य साधयिष्यमाणत्वाच्च सामान्यं अवश्यम् अङ्गीकर्तव्यम्। इतर भिन्नभिन्नत्वम् इत्यनेन निर्वाहः कर्तुं न शक्यते इत्येतत् सर्वम् अग्रे साधयिष्यते। तस्मात् तस्मिन् विषये इदानीं विचारो मास्तु। एवञ्च यतोहि पश्यन्तु, गो भिन्नभिन्नत्वम् इत्युक्तं। गो भिन्नभिन्नत्वं नाम गोत्वावच्छिन्नप्रतियोगिताकभेदवद् भिन्नत्वम् इति वक्तव्यं। परिष्कृत्य यदि वक्तव्यं तर्हि यत्किञ्चित् गो भिन्नभिन्नत्वं गवान्तरेऽपि अस्ति इति कृत्वा तेन उपयोगो न भवति। तस्मात् गोत्वावच्छिन्नप्रतियोगिताकभेदवद् भिन्नत्वम् अपोहः इति वक्तव्यं। तर्हि प्रतियोगितावच्छेदकतया गोत्वं सिद्ध्यति इत्येवं रूपेण निरूपयिष्यते। तस्मात् सामान्यम् इति भावपदार्थम् अनङ्गीकृत्य व्यवस्था नैव कर्तुं शक्यते इत्येतस्य साधयिष्यमाणत्वाच्च तद्विषये इदानीं न प्रस्तूयते। अतः प्रमाणमेव सविकल्पकं, सविकल्पकज्ञानं प्रमैव इत्यर्थः। तदुपरि पुनः बौद्धः पृच्छति, ननु तथापि कथमस्य प्रत्यक्षशब्दवाच्यत्वं निर्विकल्पकव्यवधानेन साक्षादक्षजन्यत्वाभावात् इति। साक्षादिन्द्रियजन्यं ज्ञानं खलु प्रत्यक्षमिति वक्तव्यं। ये इन्द्रियजन्यं ज्ञानं प्रत्यक्षमिति वदन्ति तैरपि साक्षादिन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इति खलु वक्तव्यं। सविकल्पकज्ञानं च साक्षादिन्द्रियजन्यं न भवति इति मत्वा पृच्छति। यतः कल्पनाः अनेकाः तत्र प्रविशन्ति, ताः सर्वापि कल्पनाः इन्द्रियप्रयुक्तभानविषयाः न भवन्ति,
इन्द्रियजन्यज्ञानविषयाः न भवन्ति, इन्द्रियेण प्रयोजयितुम् अशक्याः भवन्ति अनेकाः विषयताः। तस्मात् तथापि तस्मात् कथमस्य सविकल्पकज्ञानस्य प्रत्यक्षत्वं, यतः सविकल्पकज्ञानं निर्विकल्पकज्ञानद्वारा जायते। इदानीं तावदेव वक्तव्यं। प्रत्यक्षज्ञानं नाम साक्षात् इन्द्रियजन्यं ज्ञानं प्रत्यक्षज्ञानमिति वक्तव्यं। परन्तु निर्विकल्पकज्ञानानन्तरमेव सविकल्पकज्ञानं जायते इति भवतां मतं। एतावता पङ्क्तियोजनं सम्भवति, तावदेव। तस्मात् पृच्छति, साक्षात् इन्द्रियजन्यत्वं वक्तव्यं भवद्रीत्या विचार्यमाणे प्रथमतः सविकल्पकज्ञानम् अनन्तरं निर्विकल्पकज्ञानमिति साक्षात् इन्द्रियजन्यत्वं तत्र नास्ति। तदेव उच्यते। कथमस्य सविकल्पकस्य प्रत्यक्षशब्दवाच्यत्वं, सविकल्पकज्ञानं प्रत्यक्षम् इति कथमुच्यते? निर्विकल्पकव्यवधानेन साक्षात् अक्षजत्वाभावात् साक्षात् इन्द्रियजन्यत्वं नास्ति किल इति। अस्तु, साक्षात् वा परम्परया वा इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इति मया स्वीक्रियते इति समाधानं कर्तुं शक्यते वा इति चेत् न शक्यते। यतः परम्परया अक्षजस्य प्रत्यक्षत्वे अनुमानादीनामपि प्रत्यक्षत्वप्रसङ्गात्। पश्यतु, साक्षात् वा परम्परया वा इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इति उच्यते चेत् अनुमाने अतिप्रसक्तिः। यतोहि अनुमानमपि परम्परया इन्द्रियजन्यं भवत्येव। इन्द्रियजन्यव्याप्तिज्ञानजन्यत्वात् इन्द्रियजन्यं ज्ञानं व्याप्तिज्ञानं, व्याप्तिज्ञानजन्यत्वम् अनुमितौ अस्ति इति कृत्वा परम्परया इन्द्रियजन्यत्वम् अनुमितौ अप्यस्ति इति कृत्वा अनुमितेरपि प्रत्यक्षशब्दवाच्यत्वं स्यात् इत्यापत्तिः। इति चेत् मैवं सविकल्पकस्यापि निर्विकल्पकवदेव साक्षादक्षजत्वात्। पश्यन्तु, समाधानम् उच्यते। सविकल्पकज्ञानमपि निर्विकल्पकज्ञानवदेव साक्षादिन्द्रियजन्यमेव इत्युच्यते। ताश्चेन्द्रियानुसारेण जायन्ते पञ्चकल्पनाः, यदि त्वालोच्य सम्मील्य नेत्रे कश्चित् विकल्पयेत् प्रत्यक्षं नैव मन्यन्ते तल्लौकिकपरीक्षकाः इति। पश्यन्तु, इन्द्रियजन्यं ज्ञानं साक्षात् इन्द्रियजन्यं ज्ञानमित्येव वक्तुं शक्यं। तत्र पञ्चकल्पनाः, ताश्च इन्द्रियानुसारेण जायन्ते पञ्चकल्पनाः। द्रव्यकल्पना, जातिकल्पना, गुणकल्पना, कर्म क्रियाकल्पना, नामकल्पना इत्येवं पञ्चकल्पनाः भवन्ति। तत्र इन्द्रियानुसारेणैव जायन्ते ताः कल्पनाः। इत्युक्ते एतावदेव अस्माभिः चिन्तनीयमस्ति। यत् सर्वदा इन्द्रियानुसारेणैव, इन्द्रियबलादेव, इन्द्रियव्यापारेणैव इमाः कल्पनाः ज्ञाने भवन्ति इति वयं न वदामः, परन्तु इन्द्रियेणापि भवन्ति इति वदामः। यदा इन्द्रियेण इमाः कल्पनाः भवन्ति तदा एव तज्ज्ञानं प्रत्यक्षम् इति लोके व्यवह्रियते। यदा केवलं चक्षुषी निमील्य कश्चित् किञ्चित् कल्पयति, किमपि आलोचयति, तदा प्रत्यक्षज्ञानम् इदम् इति केनापि नोच्यते। एवञ्च चक्षुषी निमील्यापि कल्पनं सम्भवति, चक्षुषी उद्घाट्यापि कल्पनं सम्भवति। चक्षुषी उद्घाट्य यदा कल्पनं जायमानं ज्ञानं सविकल्पकं जायते, तत्रत्याः कल्पनाः इन्द्रियप्रयोज्या एव भवन्ति इति कृत्वा तत्र प्रत्यक्षज्ञानम् इति व्यवहारे दोषो नास्ति इत्युक्तम्। अपि च इत्यनेन किमुच्यते? अस्तु भो, भवदुक्तरीत्या साक्षात् परम्परया वा इन्द्रियजन्यं ज्ञानं प्रत्यक्षमिति स्वीकुर्मः, तेन को दोषः इति। एतावत्पर्यन्तं किमुक्तं? साक्षात् इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इत्येव लक्षणम् इति स्वीकृत्य उक्तम्। इदानीं तदुपरि अन्यदुच्यते। साक्षात् परम्परया वा इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इत्येव अस्तु, तथा च परम्परया इन्द्रियजन्यत्वमेव सविकल्पकज्ञानस्य इति स्वीकारेऽपि तत्र प्रत्यक्षशब्दव्यवहारस्तु भवति इति। तदेव उच्यते। अपि च परम्परया अक्षजत्वेऽपि न अनुमानादिषु प्रत्यक्षत्वप्रसङ्गः। भवता का आपत्तिः दत्ता? अनुमितौ अपि परम्परया इन्द्रियजन्यत्वम् अस्ति इति कृत्वा प्रत्यक्षशब्दव्यवहारः स्यात् इति आपत्तिः दत्ता। तस्य समाधानं मया उच्यते। एवं न भवति। पङ्कजादिष्विव योगरूढिस्वीकारेण अनुमानादिषु प्रत्यक्षशब्दस्य अप्रवृत्तेः इति। तत्र भवता का आपत्तिः दीयते? प्रत्यक्षशब्देन अनुमितेरपि व्यवहारः स्यात् इति। तत्तु न भवति इति वदामः। यतोहि तत्र यद्यद् इन्द्रियजन्यं ज्ञानं तत्सर्वं प्रत्यक्षम् इति रीत्या प्रत्यक्षशब्दव्यवहारः इति न, किन्तु प्रत्यक्षशब्दस्तु ज्ञानविशेषे योगरूढः। यथा पङ्कजशब्दः
पुष्पविशेषे योगरूढः योगरूढिं वृत्तिं लभते। यदि केवलं योगमात्रम् आश्रियते तर्हि पङ्के जायमानत्वम् अनेकेषां पदार्थानां वर्तते इति कृत्वा तेषु सर्वत्र पङ्कजशब्दप्रयोगः स्यात्। तस्मात् पङ्के यद्यज्जायते सर्वं पङ्कजमिति नोच्यते, किन्तु रूढिरप्यङ्गीक्रियते। रूढिबलात् पद्मे एव पङ्कजशब्दप्रयोगो भवति इति यथा निश्चीयते तथैव इन्द्रियेण यद्यज्जायते साक्षात् वा परम्परया वा तत्सर्वं तत्र प्रत्यक्षज्ञानम् इति नोच्यते। किन्तु प्रत्यक्षशब्दव्यवहारः खलु भवता वारणीयः अनुमितौ, तदहं वारयिष्यामि। कथम् इत्युक्ते प्रत्यक्षशब्दे योगरूढिः स्वीक्रियते। योगोऽप्यस्ति रूढिरप्यस्ति। योगस्तु कुत्र सत्यं भवदुक्तरीत्या योगस्तु अनुमितिसाधारणः, अनुमितौ अपि परम्परया इन्द्रियजन्यत्वस्य सत्त्वात्, परन्तु रूढिरप्यङ्गीक्रियते। रूढिस्तु कुत्र ज्ञानविशेषे रूढिः, तस्मात् ज्ञानविशेष एव प्रत्यक्षशब्देन उच्यते, न तु ज्ञानसामान्यं। तस्मात् अनुमितौ प्रत्यक्षशब्दव्यवहारस्तु एवं वारयितुं शक्यते इत्याचार्याणाम् आशयः। अत्र गुरुराह न पङ्कजादिषु रूढिरस्ति अवयवशक्तिव पद्मे वृत्त्युपपत्तेः इति। अत्र इयम् अवान्तरशङ्का। अत्र प्रकृते तस्य प्रत्यक्षलक्षणविचारे सम्बन्धो नास्ति, तथापि प्रसङ्गात् पृच्छति प्राभाकरः। पङ्कजादिशब्देषु रूढिरप्यस्ति इति भवता उच्यते खलु। न, रूढिरस्ति इति नाङ्गीकर्तव्यं। पङ्कजपदं योगरूढम् इति किमर्थम् उच्यते? केवलं यौगिकम् इत्येव उच्यताम् इति प्राभाकरस्य मतं। न पङ्कजादिषु रूढिरस्ति अवयवशक्त्यैव पद्मे वृत्त्युपपत्तेः इति। अवयवशक्तिः योगः, एवञ्च योगशक्त्यैव पङ्कजपदं पद्मे प्रवर्तते इति वक्तुं शक्यते किल। तस्मात् किमर्थं तत्र रूढिः कल्प्यते इति शङ्का, प्राभाकरस्य शङ्का। तदा अस्माभिः प्रष्टव्यं, भोः यदि अवयवशक्तिमात्रेण पङ्कजशब्दस्य प्रयोगः स्यात् तर्हि तत्र पङ्के जायमानेषु कीटेष्वपि पङ्कजशब्दप्रयोगः स्यात् किल इति शङ्कायां प्राभाकरस्य समाधानं तथा न। कुमुदादिषु अप्रवृत्तिस्तु, कुमुदादिषु वा कुमुदादिपुष्पान्तरेषु वा अथवा कीटादिषु वा अप्रवृत्तिः पङ्कजशब्दस्य प्रयोगाभावः कथं वक्तव्यः? तेषु अप्रयोगादेव भविष्यति। अप्रवृत्तिस्तु अप्रयोगादेव भविष्यति इत्युक्ते कोऽर्थः? अप्रवृत्तिर्नाम अप्रयोगः, अप्रयोगः अप्रयोगादेव भवति वा इत्युक्ते अयमर्थः। अस्माकं शब्दप्रयोगः सर्वोऽपि शिष्टव्यवहारानुसारेण भवति। एवञ्च प्राचीनाः अभियुक्ताः शब्दव्यवहारे अभियुक्ताः कथं शब्दप्रयोगं कुर्वन्ति इत्यालोच्य खलु वयं शब्दप्रयोगं कुर्मः। तस्मात् पूर्व अभियुक्तप्रयोगानुसारित्वात् शब्दप्रयोगस्य पूर्वपूर्वैः अभियुक्तैः कथं पङ्कजशब्दप्रयोगः क्रियते इति द्रष्टव्यं। तर्हि तैः कुमुदे प्रयोगः क्रियते वा? न क्रियते। कुत्र क्रियते? पद्मे एव क्रियते। तस्मात् तदनुसारित्वात् शब्दप्रयोगस्य शब्दप्रयोगः अन्यत्र भवति इत्यापत्तिः न भवति। अतः पङ्कजशब्दस्य कुमुदादिषु प्रयोगं वारयितुं रूढिकल्पनं नावश्यकम् इति गुरुराह। तदयुक्तं खण्डनं करोति। पङ्कजशब्दस्य पद्मे वृत्तौ का सामग्री इति चिन्तायां योगमात्रस्य कुमुदादिष्वपि सद्भावेन व्यभिचारात् रूढिरपि सामग्रीत्वेन कल्प्या इति। किमुक्तं? खण्डनस्य आशयः अवगन्तव्यः। तत्र भवता उक्तं शिष्टानां प्रयोगं दृष्ट्वा वयं प्रयोगं कुर्मः इति। सत्यमेव, शिष्टानाम् अभियुक्तानां प्रयोगं दृष्ट्वा प्रयोगं कुर्मः, परन्तु एतावता रूढिर्न कल्पनीया इति न। यतोहि शिष्टानां प्रयोगे तथा व्यवस्थया दृश्यमाने तादृशव्यवस्था किं प्रयुक्ता इति तु जिज्ञासायां रूढिस्तु कल्पनीया एव। पश्यन्तु, शिष्टाः किमर्थं तथैव नियतव्यवहारं कुर्वन्ति? शिष्टाः प्रष्टव्याः। शिष्टाः तथैव प्रयोगं कुर्वन्ति इति तु सत्यं, परन्तु ते प्रष्टव्याः, किमर्थं पङ्कजशब्दस्य कुमुदे प्रयोगो न क्रियते भवद्भिः? कर्तुं शक्यते किल इति पृष्टे यद् उत्तरं तैर्वक्तव्यं तदेव तत्र अस्माभिः समाधानं स्वीक्रियते। यतः सामग्री का इति प्रश्नः कर्तव्यः। यद्यपि योगः उभयसाधारणः, तथापि अयं शब्दः कुमुदे न प्रयोक्तव्यः। कुतः?
कुतः इत्यस्य कारणं वक्तव्यम् इत्युक्ते सामग्री वक्तव्या, नियतप्रयोगस्य सामग्री वक्तव्या। तस्मात् शब्दस्य प्रयोगस्तु वृत्त्यनुसारेण भवति। यदि वृत्तिरस्ति तर्हि प्रयोक्तुं शक्यते एव इति स्थिते वृत्तेः सङ्कोचः कर्तव्यः। वृत्तेः यदि सङ्कोचो न क्रियेत तर्हि प्रयोगो न कर्तव्यः इत्यत्र मानं न स्यात्, अन्धपरम्परा एव स्यात्। पूर्वजाः तथा प्रयोगं कुर्वन्ति, वयमपि कुर्मः इत्येतत् तु अन्धपरम्परान्यायः। तस्मात् तथा न कर्तव्यम्। अतः पङ्कजशब्दस्य पद्मे वृतौ का सामग्री, पद्मे वृतौ नाम पद्मे एव वृत्तौ, कुमुदादि व्यावृत्ते पद्मे प्रयोगे, पद्मविषयकप्रयोगे का सामग्री इति चिन्तायां। का सामग्री नाम शब्दनिष्ठा वृत्ति का, वृत्ते संकोचकं किम् इत्येवं चिन्तायाम् उत्तरं किं वक्तव्यं? योगमात्रम् इति न, योगमात्रस्य कुमुदादिष्वपि सद्भावेन व्यभिचारात् व्यभिचारवारणाय रूढिरपि सामग्रीत्वेन कल्प्या योगश्च प्रतीतो न हातुं शक्यः। तर्हि योग किमर्थम् इत्युक्ते योगस्तु प्रतीतः, सः त्यक्तुं न शक्यते इति कृत्वा सोऽपि स्वीक्रियते, त्यागे मानाभावादेव इति उभयसिद्धेः। तस्मात् पङ्कजपदं योगरूढम् इति उक्तम्। वस्तुगत्या खण्डदेवाचार्यैः एतदुपरि पुनः प्राभाकरछायया एव सिद्धान्तः व्युत्पादितः। तद्विषये अनन्तरम् अन्यत्र द्रष्टव्यम्। तस्मात् योगरूढिशक्त्या निर्विकल्पक सविकल्पक सविकल्पकयोरेव प्रत्यक्षशब्दवाच्यत्वं न अक्षापेक्षाणामपि अनुमानादीनाम् इति सिद्धम्। यद्यपि अनुमानादीनाम् इत्युक्ते अनुमित्यादिज्ञानानाम् इन्द्रियापेक्षा अस्ति परम्परया, तावतापि तत्र प्रत्यक्षशब्दव्यवहारः स्यात् इति भवता आपत्तिः दातुं न शक्यते। यतोहि शब्दव्यवहारस्य कृते अन्यदपि नियामकं लोके अस्त्येव, तत्सर्वम् आलोच्यैव शब्दव्यवहारः कर्तव्यः इत्येवं शब्दव्यवहारः स्यात् इति आपत्तिः कर्तुं न शक्यते इति अयं विषयः समाप्तः। सविकल्पकेन च द्रव्यजातिगुणकर्मनामभिः पञ्चधा विकल्पो भवति। पूर्वमपि उक्तं पञ्चकल्पनाः इत्युक्तं किल, ताश्चेन्द्रियानुसारेण जायन्ते पञ्चकल्पनाः। पञ्चकल्पनाः पञ्चधा विकल्पो भवति। के पञ्च, काः पञ्चकल्पनाः? द्रव्यकल्पना, जातिकल्पना, गुणकल्पना, क्रियाकल्पना, नामकल्पना इति। द्रव्यजातिगुणकर्मनामभिः पञ्चकल्पनाः भवन्ति। यथा वेणुमानयं, गोपोऽयं, श्यामोऽयं, गायत्ययं, गोविन्दोऽयम् इति। तत्र वेणुमानयं, दण्ड्ययम् इत्यादि सविकल्पकज्ञानं तु द्रव्यकल्पना इत्युच्यते। वेणुः, दण्डः इत्यादिकं द्रव्यम् इति। अनन्तरं गोपोऽयं, गोपत्वं नाम जातिः इति कृत्वा गोपोऽयम् इति तु जातिकल्पना। श्यामोऽयम् इति तु गुणकल्पना, श्यामत्वं गुणः। गायत्ययम् इति तु क्रियाकल्पना, गायनं क्रिया। गोविन्दोऽयम् इति नामकल्पनम् इत्येवं पञ्चधा सविकल्पकज्ञानानि भवन्ति इत्युक्तम्। प्रत्यभिज्ञा प्रत्यक्षमपि षष्ठो विकल्प इति केचित् इति। अत्र केचित् बौद्धाः किं मन्यन्ते, प्रत्यभिज्ञा प्रत्यक्षम् इति किञ्चित् अस्ति किल, तद् षष्ठविकल्पः इति अत्र पञ्चसु विकल्पेषु नान्तर्भवति इति वदन्ति। किमर्थं ते तथा वदन्ति इत्युक्ते प्रत्यभिज्ञा नियमेन व्यक्तिविषयिणी भवति। सोऽयं देवदत्तः इति व्यक्त्यंशे किल प्रत्यभिज्ञा, तस्मात् जातिविकल्पः अयम् इति वक्तुं न शक्यते, द्रव्यविकल्पः इत्यपि वक्तुं न शक्यते। यतोहि द्रव्यविकल्पस्थले मतुप्रयोगः नियमेन भवति। दण्डवान् अयम्, दण्डवान् अयम् इति मधुबन्तप्रयोगः। मत्वर्थप्रत्ययं कञ्चन योजयित्वा प्रयोगस्तु अवश्यं भवति। प्रत्यभिज्ञायां तथा उल्लेखो न दृश्यते, सोऽयम् इत्येव। तत्र सोऽयं देवदत्तः इत्युक्ते देवदत्तत्ववान् इत्येवं रीत्या नास्ति। देवदत्तत्वम् इति कश्चन धर्मः एवं रीत्या नास्ति। व्यक्तिविषयिणी इयं प्रत्यभिज्ञा। एवं द्रव्यविषयिणी नास्ति। द्रव्यविषयिणी नास्ति इत्युक्ते देवदत्तः इति व्यक्तिस्तु द्रव्यं भवेत् किल इति कृष्ट्वा मत्वा द्रव्यविकल्पः इति न वक्तव्यम्। द्रव्यविकल्प इति कः उच्यते, यत्र द्रव्यं प्रकारतया भासते यस्मिन् विकल्पे स एव द्रव्यविकल्पः। पश्यन्तु, वेणुमानयं द्रव्यं प्रकारतया भासते, तत्र द्रव्यं प्रकारतया भासते वा प्रत्यभिज्ञायां? नास्ति, विशेष्यतया भासते। तस्मात् अयं द्रव्यविकल्पो न। जातिविकल्पो भवति वा? न भवति। यतः
व्यक्तिः खलु प्रत्यभिज्ञायते, तत्र जातिर्नास्ति। व्यक्तिमात्रविषयिणी प्रत्यभिज्ञा, तत्र जातिं नावगाहते। यदि जातिविषयिणी तर्हि जातिरेव प्रत्यभिज्ञायते इति वक्तव्यं। तत्र कुत्रचित् जातिविषयिणी प्रत्यभिज्ञा इत्युच्यते। सेयं दीपज्वाला इत्यत्र तत्र व्यक्तिविषयिणी प्रत्यभिज्ञा न, सा जातिविषयिणी प्रत्यभिज्ञा। तर्हि जातिविकल्पः इति भवति वा? न भवति। जातिविषयिणी प्रत्यभिज्ञा न जातिविकल्पः। जातिविकल्पो नाम कथं भवेत्? यस्मिन् विकल्पे जातिः प्रकारो भवति स एव जातिविकल्पः। सेयं दीपज्वाला इति तु जातिविकल्पो न, यतः जातिरेव तत्र विशेष्या इति कृत्वा अयं जातिविकल्पो न। एवं श्यामोऽयं गुणविकल्पः, गायत्ययं सोऽयं देवदत्तः इत्यत्र गुणो वा क्रिया वा किमपि नोच्यते। तस्मात् अयं चतसृषु कल्पनासु नान्तर्भवति। अस्तु, नामविकल्पना तु भवति किल इति। नामविकल्पनायां किमर्थम् अन्तर्भावो न भवति इत्युक्ते न भवति, यतः तिरश्चामपि प्रत्यभिज्ञा जायते, नामोल्लेखं विनापि प्रत्यभिज्ञा जायते किल। तस्मात् नामविकल्पनायामपि अन्तर्भावो न भवति इति मत्वा प्रत्यभिज्ञा प्रत्यक्षं षष्ठो विकल्प इति वदन्ति। तन्न नामकल्पनायाम् अन्तर्भावात्, नामकल्पनायामेव अन्तर्भावः इत्युच्यते। कथं? नाम्ना हि पूर्वम् अनुभूतरूपे स्मारिते तद्रूपविशिष्टतया अर्थस्य कल्पना नामकल्पना इत्युच्यते। अत्र इदं लक्षणम्। अर्थस्य पूर्वानुभूतस्य अर्थस्य इदानीम् ऐक्यज्ञानं नामकल्पना इत्येव। तत् नाम्नः स्मरणम् अवश्यम् अपेक्षते इति नास्ति। नामवाच्यत्वेन पूर्वम् अनुभूतं चेत् नामवाच्यत्वेन इदानीं ज्ञायते तावदेव। एवञ्च तिरश्चाम् अपि प्रत्यभिज्ञा भवति, सापि नामकल्पना इति वक्तुं शक्यते। नामकल्पनायां नाम्नः उल्लेखः अवश्यम् अपेक्षते इति नियमो नास्ति इत्येवं रीत्या प्रत्यभिज्ञा अपि नामकल्पनायाम् अन्तर्भावयितुं शक्यते इति अभिप्रायेण शास्त्रदीपिकायामपि अयं विषयः स्पष्टीकृतः। एवञ्च नामविकल्पनः इत्यत्र नाम्नः उल्लेखस्तु नियतो न। क्वचित् नाम्नः उल्लेखो भवति, कुत्रचित् न भवति इति स्वीक्रियते चेत् प्रत्यभिज्ञापि नामविकल्पना इति वक्तुं शक्यते इति अत्र ग्रन्थस्य आशयः वक्तव्यः। नाम्ना हि पूर्वानुभूते स्मारिते तद्रूपविशिष्टतया अर्थस्य कल्पना नामकल्पना इत्युच्यते। तेन गोविन्दोऽयम् इत्यस्य अयमर्थः। योऽसौ अस्माभिः गोविन्दशब्दवाच्यतया पूर्वं गृहीतः स एवायम् इति। एवञ्च स एवायम् इत्येव प्रत्यभिज्ञायाम् अंशः। गोविन्द इति तु पूर्वं गृहीतमिति कृत्वा तथा उल्लेखो भवति तावदेव। यदा तु शब्दवाच्यत्वम् अतन्त्रीकृत्य पूर्व अपररूपयोरैक्यावगमः एव ऐक्यावगमे एव तात्पर्यं, तदा स एवायम् इति प्रत्यभिज्ञा स्पष्टा भवति। अत एव उक्तं तिरश्चामपि भवति। तत्र तावता नामविकल्पना न इति न। सा च प्रत्यभिज्ञा संस्कारसहितेन इन्द्रियेण एकज्ञानत्वेन जायते इति। सा च प्रत्यभिज्ञा एकज्ञानत्वेन जायते। एकज्ञानत्वेन जायते इत्युक्ते कोऽर्थः? एकं ज्ञानम् इत्येवम् उल्लेखयोग्यं भवति इत्यर्थः। एकम् इदं ज्ञानम् इति उल्लेखयोग्यतया जायते। तत्र ज्ञाने एकज्ञानत्वं विषयो भवति इति न। एकज्ञानत्वम् इति एकः प्रकारः प्रत्यभिज्ञायाम् अस्ति इति न मन्तव्यम्। एकमिदं ज्ञानं यद्यपि तत्र अंशद्वयमस्ति, परन्तु एकमिदं ज्ञानम् इति व्यवहारयोग्यं तद्भवति इत्यर्थः। एकज्ञानत्वेन जायते इत्यस्य। किमर्थं तथा उक्तम् इत्युक्ते, यद्यपि तत्र अंशद्वयमस्ति, सा च प्रत्यभिज्ञा संस्कारसहित इन्द्रियसन्निकर्षेण। संस्कारस्यापि अपेक्षा अस्ति, इन्द्रियसन्निकर्षस्यापि अपेक्षा अस्ति। विशेष्येण सह इन्द्रियसन्निकर्षः, प्रकारेण सह संस्कार प्रकारांशे संस्कारप्रयुक्तता, एतद्वयम् अपेक्षते। तथा च सः इति अयम् इति च द्वे भाने जायेते। अत्र भानं नाम प्राकट्यम् इत्यर्थः। नैयायिकरीत्या भानं नाम विषयता इति उच्यते। नैयायिकैः भानं नाम किम् इत्युक्ते विषयता इति उच्यते। अत्र विषयता स्थाने अस्माकं मीमांसकानां किमस्ति? प्राकट्यम् इति वक्तव्यं। तर्हि अत्र द्वयं प्राकट्यद्वयम् अस्ति, यतः अंशद्वयं तत्र प्रकटम् अस्ति। अंशद्वयं प्रकटमस्ति, सः इति अयम् इति च। तस्मात् सः अयम् इति द्वे भाने जन्येते। तत्र सः इति भानं सः इति भानजननशक्तिः संस्कारकृता इत्युक्ते संस्कारेण सः इत्यंशे प्राकट्यम् उत्पाद्यते। अयम् इति भानजननशक्तिः इन्द्रियकृता, अयम् इत्यंशे भानं प्राकट्यं
इन्द्रियेण उत्पाद्यते इत्येवं प्राकट्यद्वय वत् इदं ज्ञानं प्राकट्यद्वयं तत्र विषयद्वये जायते ज्ञानं च एकम् इत्येवम् इत्यलम् अनेन इति सः विषयः उपसंह्रियते। इह च प्रत्यक्षज्ञानेषु विवक्षाभेदेन इन्द्रियस्य सन्निकर्षस्य ज्ञानस्य वा करणत्वं भवति। अतः सिद्धम् इन्द्रियसन्निकर्षजं प्रमाणं प्रत्यक्षमिति। इदं पूर्वमेव उक्तम्। एतावता वयं फलप्रमाणवादिन इति गीयामहे इत्यत्र यदुक्तं तदेव। इन्द्रियस्य करणत्वे ज्ञानं प्रमा, ज्ञानस्य करणत्वे प्राकट्यं प्रमा इत्येवं व्यवहाराः जायन्ते इति। गुरुस्त्वाह साक्षात् प्रतीतिः प्रत्यक्षम्। साक्षात् प्रतीतिः प्रत्यक्षम् इति गुरोः मतम्। तच्च मेयमातृ प्रमास्वरूपम् इति त्रिपुटं भवति। इदमपि पूर्वमेव उक्तं। प्राभाकरमते प्रत्यक्षज्ञाने त्रिपुटी भासते, पुटत्रयं भवति। मेयं माता मानम् इति। मेयः विषयः, माता प्रमाता, अहमर्थः आत्मा, अनन्तरं प्रमा मानं विषयो न प्रमा विषयः। एतत् प्रमा स्वयं भासते, प्रमा विषयः इति न वक्तव्यं। प्रमा स्वप्रकाशः भवति प्राभाकरमते। विषयः केवलं घटादिः विषयः एव विषयतया भासते। अहम् इति पदार्थस्तु आश्रयतया प्रकाशते इति वक्तव्यम् इति। तत्र प्राभाकरस्य उपरि प्रश्नः कर्तव्यः, तत्र किमिदं साक्षात्वं नाम? ननु साक्षाद्धीः स्वरूपधीः। प्राभाकरो वदति साक्षात् ज्ञानं नाम स्वरूपज्ञानम् इत्यर्थः। किं नाम स्वरूपज्ञानम् इति चेत् तत्र स्वरूपम् इति शब्दः अन्यसम्बन्धितया गृह्यमाणं रूपं स्वरूपं न। यद्यपि स्वनिष्ठं रूपमेव तद् भवेत्। इदानीम् अनुमितिः वर्तते, अनुमितौ वह्निः भासते, तत्र वह्नित्वं भासते। वह्नित्वं नाम वह्नित्वं अन्यत् किञ्चित् भासते, पर्वतीयत्वं भासते। अनुमितौ पर्वतीयत्वं भासते। पर्वतीयत्वं स्वनिष्ठं नास्ति वा? तत् स्वरूपं न भवति वा वह्नेः इत्युक्ते न भवति। यतः पर्वतीयत्वं वह्नेः स्वरूपं न। यतः अन्यसम्बन्धितया ज्ञायमानं यत् रूपं तत् स्वरूपं न। वेदान्ते शास्त्रेपि अद्वैतसम्प्रदाये स्वरूपलक्षणम् इत्युच्यते किल। जगत्कारणत्वं ब्रह्मणः स्वरूपलक्षणम् इति नोच्यते। किमर्थं? जगत्कारणत्वं ब्रह्मणि नास्ति इति वा? अस्ति किल, व्यावहारिकं जगत्कारणत्वं ब्रह्मणि स्वीक्रियते, परन्तु तत् स्वरूपलक्षणं न इति कुतः उच्यते? तत् स्वरूपं न इति कथनस्य आशयः अन्यसम्बन्धितया ज्ञायमानत्वात्। अन्यसम्बन्धितया ज्ञायमानं रूपं स्वरूपम् इति नोच्यते इति अयं शास्त्रव्यवहारः। तस्मात् यथा तत्र निरूपयन्ति तद्वदेव अत्रापि स्वरूपम्। इदानीं पिता इत्युच्यते, पितृत्वं स्वरूपं न। कस्यचित् मनुष्यस्य पितृत्वमस्ति, पितृत्वं स्वरूपं न। यतः पुत्रसम्बन्धितया ज्ञायमानं रूपं तत् स्वरूपं न। एवं रूपेण ज्ञातव्यम्। तथा च प्रकृते किम् आयातम् इत्युक्ते इन्द्रियसन्निकर्षेण जायमानं ज्ञानं स्वरूपविषयकं भवति। इत्युक्ते अन्यसम्बन्धितया ज्ञायमानानि रूपाणि तत्र विषयो न भवति। भवतु वा मा वा, स्वरूपं तु अवश्यं विषयो भवति इति। अनुमितौ तथा नास्ति। अनुमितौ वा शाब्दबोधे वा तथा नास्ति। शाब्दबोधे कश्चित् पदार्थो भासते चेत् अवश्यम् अन्यपदार्थसम्बन्धितया भासते, कार्यान्वितत्वेन भासते, विशिष्य प्राभाकरमते। अनुमितौ अपि वह्निर्यदा भासते केवलं वह्नित्वेन भासते इति न, किन्तु धूमव्यापकत्वेन भासते, पक्षसम्बन्धित्वेन भासते इत्येवम् अन्यसम्बन्धितया केवलं वह्नित्वेन न भासते एव। प्रत्यक्षे तु वह्नित्वेनापि भासते इति विशेषः इति प्राभाकरस्य आशयः। तदेव उक्तम् अक्षाद्धि स्वेनैव रूपेण भानं लिङ्गादिभ्यस्तु परसम्बन्धिरूपेणैव अग्न्यादीनां भानाद् असाक्षात्वम् इति। लिङ्गेन यदा वह्निर्भासते तदा लिङ्गव्यापकत्वेनैव भासते, न तु वह्नित्वेन केवलेन रूपेण इति कृत्वा अनुमितिः साक्षात् स्वरूपज्ञानं न, वह्निः स्वरूपज्ञानं न। इन्द्रियं तु स्वरूपमात्रं गोचरीकर्तुं प्रभवति इति कृत्वा साक्षाद्धीः प्रत्यक्षम् इति तेषां निर्वचनमस्ति। इति चेत् तत्र खण्डयति, तर्हि नामादिपरसम्बन्धिरूपेण भानात् सविकल्पकस्य असाक्षात्वं स्यात्। इदं खण्डनं स्पष्टं। यतः सविकल्पकज्ञानं प्रत्यक्षमिति त्वया स्वीक्रियते खलु, स्वीक्रियते। तर्हि
तत्र नामादिसम्भव परसम्बन्धिरूपं भासते इति कृत्वा तत्र असाक्षात्वं स्यात्। तदा प्राभाकरः वदति अथ तत्र परसम्बन्धिरूपभाने सत्यपि स्वरूपधीरप्यस्ति खलु इति। परसम्बन्धित्वेन भासताम्, स्वरूपेणापि भासते किल अयं विशेषः। एवञ्च प्रत्यक्षज्ञाने परसम्बन्धिरूपं किमपि न भासते इति न वदामि, परन्तु स्वरूपेणापि भासते। वह्निः यदा प्रत्यक्षीक्रियते चक्षुषा तदा वह्नित्वेन केवलेन रूपेणापि भासते इति विशेषः। अनुमितौ तु कथमपि तथा न भासते इति उच्यते। तर्हि अनुमानादिष्वपि तथा भावात् साक्षात्वं स्यात् इति। अथ तत्र परसम्बन्धिरूपभाने सत्यपि स्वरूपधीरप्यस्ति इत्युच्यते चेत् अनुमितौ अपि स्वरूपधीरप्यस्ति इति खण्डनं करोति। यतः अनुमितौ भवदुक्तं स्वीकुर्मः, पक्षसम्बन्धित्वेन वह्निर्भासते, कदाचित् धूमव्यापकत्वेनापि भासते, एतावता वह्नित्वेन न भासते इति तु न, वह्नित्वेनापि भासते इत्यवश्यम् अङ्गीकर्तव्यम्। तस्मात् केवलवह्नित्वनिष्ठप्रकारतानिरूपितविशेष्यता वह्नौ अवश्यम् इष्यते एव, अनुमितीया इष्यते। तस्मात् अनुमितेरपि साक्षात्वं भवदुक्तरीत्या चेत् स्यादेव। एवम् आत्मस्वात्मनोस्तु सर्वज्ञानेषु प्रत्यक्षत्वकथनं निराकरिष्यामः, तच्च विषयपरिच्छेदे निराकरिष्यामः इति आशयः। भवतां प्रतिज्ञायां कथमस्ति, आत्मापि सर्वज्ञानेषु प्रकाशते, ज्ञानस्वरूपम् अपि स्वयं प्रकाशते इत्येतत् सर्वं भवतां मतं यदस्ति तत् अग्रे निराकरिष्यामः इति आस्तामेतत्। कल्पनापौढमभ्रान्तं प्रत्यक्षम् इति बौद्धानां मतं। पूर्वमपि विचारितमिदं। कल्पनया अपौढम् अभ्रान्तं प्रत्यक्षम्। अभ्रान्तं प्रत्यक्षं किं भवति, कल्पनया अपौढम्। इन्द्रियेण वस्तुस्वरूपमात्रं ग्रहीतुं शक्यं, तस्मात् वस्तुस्वरूपमात्रगोचरं यत् ज्ञानं तदेव अभ्रान्तं प्रत्यक्षं भवति इति बौद्धाः वदन्ति। कल्पनापौढपदेन सविकल्पानां निरासः। सविकल्पकज्ञानानां कल्पनासहितत्वमेव अस्ति, न तु कल्पनारहितत्वम् इति कृत्वा सविकल्पकज्ञानेषु प्रत्यक्षत्वम् अभ्रान्तत्वं वारयितुं, भ्रान्तत्वमेव तत्र अस्ति इति तद्विदासाय कल्पनापौढम् इति दलं। कल्पनापौढत्वे सति किम् एवं कल्पनापौढपदेन सविकल्पकानां निरासः, अभ्रान्तपदेन कल्पनापौढत्वे सति अभ्रान्तत्वं प्रत्यक्षत्वम् इति बौद्धमते प्रत्यक्षलक्षणं। कल्पनापौढत्वे सति अभ्रान्तत्वम् इति। कल्पनापौढशब्देन सविकल्पकज्ञानस्य निरासो जातः। अभ्रान्तपदेन निर्विकल्पकेऽपि भ्रमत्वेन अभिमतानां केशोण्ड्रगादिज्ञानानाम् इति। तत्र निर्विकल्पकोऽपि कश्चित् भ्रमो भवति इति बौद्ध एकदेशिनां शून्यवादिनां मतम् अस्ति। शून्यवादिनः किं वदन्ति, निरधिष्ठानख्यातिं वदन्ति। तैः इदमेव एकं स्थलम् उद्ध्रियते, केशोण्ड्रगभ्रमः इति। केशोण्ड्रगभ्रमो नाम चक्षुषः निष्पीडने कृते आकाशे दृश्यमाने, आकाशे केशानां समूहः, केशरोमाणां किञ्चित् पुञ्जमिव किमपि दृश्यते इति अस्माकम् अनुभवः भवति। चक्षुर्निपीडने कृते यदा सालोके आकाशे चक्षुर्व्यापारः क्रियते, चक्षुर्निष्पीडनं कृत्वा तदा किमपि तत्र केशानां पुञ्जमिव किञ्चित् दृश्यते, तदेव केशोण्ड्रकम् इति शब्देन उच्यते। अयं केशोण्ड्रकभ्रमः इति। अयं निर्विकल्पकभ्रमः इति कथम् उच्यते इत्युक्ते, केशोण्ड्रकभ्रमत्वेन तत् प्रतीयते इति न, तर्हि सविकल्पकज्ञानमेव भवति, परन्तु यत्किमपि इति रीत्या प्रतीयते। तत् कुत्र अध्यासः इति नास्ति। पश्यन्तु, शुक्तौ रजतस्य अध्यासः आरोपः इतिवत् अत्र कुत्र आरोपः इति तु वक्तुं न शक्यते। आकाशे आरोपः इति न वक्तव्यम् इति तेषाम् आशयः। तस्मात् निरधिष्ठान असत्ख्यातिः, असदेव किञ्चित् तत्र प्रकाशते इति उपपादनाय इदं स्थलं ते स्वीकुर्वन्ति। इदं च निर्विकल्पकभ्रमस्य उदाहरणत्वेन शून्यवादिभिः स्वीकृतमस्ति माध्यमिकैः। तस्मात् तान् प्रति यदा लक्षणं क्रियते तदानीं तत्र निर्विकल्पकभ्रमस्य प्रत्यक्षत्वं मास्तु इति कृत्वा तद्वारणाय अभ्रान्तत्वं निवेशितं लक्षणे इति। तदपि खण्डनीयम् इदानीं। तदपि सविकल्पकस्य प्रत्यक्षत्व साधनात्
अव्याप्तम् इति सविकल्पकज्ञानं प्रत्यक्षम् इति अस्माभिरेव पूर्वमेव समर्थितं तस्मात् पुनः खण्डनं नापेक्ष्यते तत् खण्डितप्रायमेव यत् पुनः भूतभविष्यदादि विषयं योगिज्ञानम् ईश्वरज्ञानं च इन्द्रियसन्निकर्षजत्वाभावेपि अपरोक्षमस्ति इति तत् संग्रहणाय अपरोक्षप्रमाव्याप्तं प्रत्यक्षम् इति लक्षयितव्यम् इति तार्किकैरुक्तं तदप्ययुक्तम् तत्र योगिज्ञानमस्ति तत् भूतभविष्यद्विषयं भवति तत्र इन्द्रियसन्निकर्षजन्यत्वं नास्ति एवं ईश्वरज्ञानमपि अस्ति तत्र इन्द्रियजन्यत्वं नास्ति ईश्वरस्य इन्द्रियानङ्गीकारात् जन्यत्वमेव नास्ति एवञ्च योगिज्ञानस्य ईश्वरज्ञानस्य च संग्रहाय किं लक्षणं कर्तव्यम् इति चेत् अपरोक्षप्रमाव्याप्तं प्रत्यक्षम् इति लक्षयितव्यम् इत्युक्तम् अपरोक्षप्रमाव्याप्तं प्रत्यक्षम् अपरोक्षप्रमाव्याप्तत्वं नाम किम् इत्युक्ते साक्षात् करोमि अपरोक्षप्रमा इत्युक्ते कोऽर्थः साक्षात् करोमि इत्येवम् अनुव्यवसाय योग्या प्रमा साक्षात् करोमि इत्यनुव्यवसाय विषयत्व योग्यत्वम् इदमेव अपरोक्षप्रमाव्याप्तत्वम् यदा अस्माकं प्रत्यक्षज्ञानं जायते तदा तदनन्तरं घटमहं साक्षात् करोमि इत्येवम् अनुव्यवसायात्मिका प्रमा जायते इयमेव अपरोक्षप्रमा इत्यनेन उच्यते अपरोक्षत्वेन रूपेण विषयम् अवगाहमाना प्रमा इयम् अपरोक्षप्रमा इति शब्देन उच्यते अत्र लक्षणवाक्ये अपरोक्षप्रमा व्याप्तत्वं नाम अपरोक्षत्वेन रूपेण विषयं विषयज्ञानम् अवगाहमानः यः अनुव्यवसायः तादृश अनुव्यवसाय विषयत्वं प्रत्यक्षज्ञानस्यैव भवति यतः प्रत्यक्षज्ञानोत्तरमेव साक्षात् करोमि इत्यनुव्यवसायो भवति तस्मात् तादृशं ज्ञानं प्रत्यक्षम् इति इदं लक्षणं वक्तव्यम् इदं च ईश्वरज्ञानेऽप्यस्ति योगिज्ञानेऽप्यस्ति इत्येवं लक्षणसमन्वयो भवति इति तार्किकाः वदन्ति तदप्ययुक्तं नाम तस्य अपेक्षा नास्ति इत्येव यतः प्रत्यक्षस्य विद्यमानोपलम्भनत्वनियमात् भूतादीनां प्रत्यक्षत्वस्य अनुपपत्तेः इति अत्र शोधनं कर्तव्यं विद्यमानोपलम्भनियमात् इति न विद्यमानोपलम्भनत्वनियमात् उपलम्भः इति कर्तुं शक्यते प्रत्यक्षज्ञानपरतया परन्तु सूत्रे उपलम्भनत्वम् इति शब्दः अस्ति तथैव स्यात् इति भाति अस्तु शोधनं न कृतं चेदपि महान् दोषो नास्ति भवतु विद्यमानोपलम्भनियमात् अथवा विद्यमानोपलम्भनत्वनियमात् भूतादीनां प्रत्यक्षत्वस्य अनुपपत्तेः भूतादीनां नाम नष्टानां पदार्थानाम् अतीतानां पदार्थानां प्रत्यक्षज्ञानविषयत्वमेव नाङ्गीक्रियते इति एवञ्च योगिज्ञानम् अतीतविषयकम् तथापि प्रत्यक्षं भवति इत्येतत् कथनम् अयुक्तं यतोहि अतीतेषु विषयेषु इन्द्रियसन्निकर्षो न भवति ननु योगजप्रत्यासत्तिरेव इन्द्रियसन्निकर्षः अस्तु इत्युक्ते यः कोऽपि उच्यतां योगजप्रत्यासत्तिरपि प्रत्यासत्तिः इति न वक्तव्यम् इन्द्रियस्य अतीतेन विषयेण सन्निकर्षो नैव कर्तुं शक्यते केनापि शास्त्रेण उच्यते चेदपि तत् नाङ्गीकर्तुं शक्यते इत्येवं तदा अनङ्गीकृत्य इदं खण्डयन्ति भूतादीनां प्रत्यक्षत्वस्याप्यनुपपत्तेः इति तत्र प्रसिद्धः वार्तिककारश्लोकः अस्ति यत्राप्यतिशयो दृष्टः स स्वार्थानतिलङ्घनात् भूतसूक्ष्मादिदृष्टौ स्यात् न रूपे श्रोत्रवृत्तिता इति रूपं श्रोत्रेण दृश्यते योग सामर्थ्येन इति तु नास्ति चक्षुरादीनां स्वाभाविकं यत् सामर्थ्यं तत्र कश्चन अतिशयो भवति तावदेव तेन सूक्ष्मवस्तु परिज्ञानं सम्भाव्यते न तु रूपं चक्षुषा दृश्यते तत् श्रोत्रेन्द्रियेणापि रूपं दृश्यते इति स्थितिः आयाति इति नास्ति तस्मात् नियता योग्यता व्यवस्था अवश्यं कर्तव्या एव एवञ्च अतीतविषयोऽपि चक्षुषा गृह्यते इन्द्रियेण गृह्यते इति तु न वक्तव्यम् इति योगसन्निकर्षस्य तादृशं सामर्थ्यं निराक्रियते तस्मात् ईश्वरविषये किं वक्तव्यम् इति तु अग्रे वक्ष्यामः तस्मात् अस्मदुक्तं प्रत्यक्षलक्षणं रमणीयम् इत्येवं प्रत्यक्ष परिच्छेदः उपसंह्रियते इन्द्रियव्यतिरिक्तानि द्रव्याण्येषाञ्च जातयः प्रायश्च गुणकर्माणि प्रत्यक्षाणि इति वक्ष्यते इति प्रत्यक्षेण किं किं गृह्यते इत्युक्ते प्रायेण गुणाः कर्माणि
गृह्यन्ते प्रायेण द्रव्याणां ग्रहणं भवति इन्द्रियव्यतिरिक्तानि द्रव्याणि इन्द्रियस्य इन्द्रियवेद्यत्वं नास्ति तस्मात् इन्द्रियव्यतिरिक्तानां द्रव्याणाम् इन्द्रियवेद्यत्वं जातीनाम् इन्द्रियवेद्यत्वम् अत्र कश्चन प्रश्नः कृतः आसीत् पूर्वस्मिन् पाठे तत्र गुणत्वजातौ अपि जाति स्वीक्रियते गुणत्वजातौ अपि यदा सत्ताजाति स्वीक्रियते तर्हि सत्ताजातेः प्रत्यक्षं वक्तुम् इतोपि संयुक्तता तदात्मतादात्म्यमिति सन्निकर्षः वक्तव्यः किल इति सः प्रश्नः कथं समाधातव्यः इति चेत् सुलभं वस्तुगत्या अत्यन्तसुलभं समाधानं पश्यन्तु सत्ताजातिः प्रत्यक्षीकर्तव्या अस्माभिः तावदेव सा केवलं गुणत्वजातौ एव वर्तते इति न जातौ वर्तते इत्युक्तं तर्हि द्रव्यत्वजातौ अपि भवति तर्हि संयुक्ततदात्मतादात्म्येन गृहीतुं शक्यते इति कृत्वा संयुक्तं द्रव्यं तत्र द्रव्यत्वजातिरस्ति तत्र सत्ताजातिरस्ति इति कृत्वा सा द्रव्यत्वजातौ विद्यमाना सत्ताजातिरेव गुणत्वजातौ अपि विद्यते सा च भिन्ना नास्ति एवञ्च गुणत्वजातिवृत्तित्वेन रूपेण सत्ताजातिः गृह्यते इति तु स्थितिर्नास्त्येव नैयायिकानामपि तथा नास्ति तर्हि नैयायिकमतेपि परमाणु पृथ्वीत्वजातिरस्ति परन्तु परमाणुवृत्तितया सा ग्रहीतुं न शक्यते घटादिवृत्तितया गृह्यते तस्मात् सा पृथ्वीत्वजातिरेकैव इति कृत्वा तस्याः ग्रहणाय अन्यत्र तस्याः ग्रहणाय यः सन्निकर्षः स एव सन्निकर्षः पर्याप्तः इति कृत्वा सन्निकर्ष आधिक्यं तु न भवति इति एकं समाधानम् अथवा संयुक्ततादात्म्यमित्येव सर्वत्र सन्निकर्षः अस्तु इति प्रथमपक्षे वा योजनीयम् इति समाधानं वक्तव्यम् इतः परम् अन्ये केचन प्रश्नाः सन्ति चेत् पृच्छन्तु मया तु अवकाशः समापनीयमिति कृत्वा पूर्णः अवकाशः स्वीकृतः समापितं च इदानीं प्रश्नः अस्ति चेत् प्रष्टुं शक्यते प्रश्नाः सन्ति चेत् पृच्छामः नास्ति चेत् विरमामि पङ्क्त्यर्थः आगतः इति भाति आमाचार्य एवं तर्हि प्रत्यक्षखण्डः प्रत्यक्षपरिच्छेदः एतावता उपसंह्रियते अनुमानप्रभृति पाठनाय अन्ये विद्वांसः आगमिष्यन्ति एतावता मम पाठः एतावता मया उपसंह्रियते अमुम् अवकाशं दत्तवतः सर्वान् नमस्कृत्य धन्यवादं कार्तज्ञं च उक्त्वा अहं विरमामि आचार्यमतपाथोधौ बालानपि निनीशतां भीमतां कोऽपि गोपालपोतः पोतैवास्तु नः श्रीगुरुभ्यो नमः ओं तत्सत् श्रीगुरुभ्यो नमः सारस्वतग्रन्थाध्ययनमाला इति कार्यक्रमः योऽस्माकं प्रचलति तत्र द्वितीये कुसुमे मानमेयोदयग्रन्थाध्ययनं प्रचलति तत्र एतावता प्रत्यक्षपरिच्छेदं निरूपितवद्भ्यः महेश्वरनाचार्येभ्यः हार्दान् धन्यवादान् वेदविज्ञानशोधसंस्थानपक्षतः कर्नाटकविश्वविद्यालयपक्षतः च समर्पयामि। छात्रेभ्यः च सूचना श्वः आरभ्य उपमानपरिच्छेदस्य अध्यापनं कुर्वन्ति डॉक्टर विजय शर्माचार्याः तत्र सश्रद्धं भागं गृह्णीमः। समापयामः।